विदिताखिलशास्त्रसुधा जलधे महितोपनिषत्कथितार्थनिधे हृदये कलये विमलं चरणं भवशङ्करदेशिकमे शरणम् करुणावरुणालय पालय मां भवसागरदुःखविदूनहृदम् रचयाखिलदर्शनतत्त्वविदं भवशङ्करदेशिकमे शरणम् भवता जनता सुहिता भविता निजबोधविचारणचारुमते कलयेश्वरजीवविवेकविदं भवशङ्करदेशिकमे शरणम् भव एव भवानिति मे नितरां समजायत चेतसि कौतुकिता मम वारय मोहमहाजलधिं भवशङ्करदेशिकमे शरणम् सुकृतेऽधिकृते बहुधा भवतो भविता समदर्शनलालसता अतिदीनमिमं परिपालय मां भवशङ्करदेशिकमे शरणम् जगतीमवितुं कलिता कृतयो विचरन्ति महामहसच्चलतः अहिमां सुरिवात्र विभासि गुरो भवशङ्करदेशिकमे शरणम् कुरु पुङ्गवपुङ्गवकेतनते समतामयतां न हि कोऽपि सुधीः शरणागतवत्सलतत्त्वनिधे भवशङ्करदेशिकमे शरणम् विदितान मया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो धृतमेव विधेहि कृपां सहजां भवशङ्करदेशिकमे शरणम् भवशङ्करदेशिकमे शरणम् भवशङ्करदेशिकमे शरणम् इति तोटकाष्टकं सम्पूर्णम्।